श्री गणपति अथर्वशीर्षम्। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैः तुष्टुवागुंसस्तनूभिः, वशेमा देवहितं यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति न पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि। अवतमाम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजान् मम स्व्यम् अवपश्चात्वात् अवपुरस्त्वात् अवोत्तरात्वात् अवदक्षिणात्वात् अवोच्चोर्ध्वात्वात् अवोध्वर्वात्वात् सर्वतो मां पाहि पाहि समन्त्यात्। त्वं वाङ्मयस्तं चिन्मयः, तमां दमयस्तं ब्रह्ममयः, तं सच्चिदानन्दद्वितीयोऽसि, तं प्रत्यक्षं ब्रह्मासि, तं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते, सर्वं जगदिदं तत्त्वोत्तिष्ठति, सर्वं जगदिदं त्वयि लयमेष्यति, सर्वं जगदिदं त्वयि प्रत्ययति। तं भूमिरापो नलोः नीलो नभः, तं चत्वारि वाक्पदानि, तं गुणत्रयातीतः, तं अवस्थात्रयातीतः, तं देहत्रयातीतः, तं कालत्रयातीतः, तं मूलाधारस्थितोऽसि नित्यं, तं शक्तित्रयात्मकः, त्वं योगिनो धरन्ति नित्यं, तं ब्रह्मास्तं विष्णुस्तं रुद्रस्तं द्रंश्रं वायुस्तं सूर्यस्तं, तं चन्द्रमास्तं ब्रह्म भूर्भुवस्वरं गणादिं पूर्वमुच्चारवर्णादिं तदनन्तरं अनुस्वार परतर अर्धेन्दुदुलीशितं तारेण हृद्यम्। एतत्तव मनुष्यरूपं ककारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरोत्तररूपं नादो सङ्धनां सङ्गन संहिता संधि शैषा गणेशविद्वा गणकऋषि निचरत् गायत्री छन्द श्रीमहागणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं हृदं च वरदं हस्तैर्भीमं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्तं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणं मच्युतम् आविर्भूतं च शिष्टयादौ प्रकृते पुरुषात् परम् एवं धरातीय नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमो प्रमथपतये नमस्ते अस्तु लम्बोदराय अङ्कदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदामूर्तये नमः। एतद् अथर्वशीर्षं यो विधीते स ब्रह्म भूयाय कल्पते, स सर्वविद्भिर्बाधयते, स सर्वतः सुखमेधते, स पञ्चमहापापात् प्रमुच्यते। सायं ध्यानो दिवसकृतं पापं नाशयति, प्रातर्ध्यायेन रात्रिकृतं पापं नाशयति, सायं प्रातः प्रयुञ्जानो पापो पापो भवति, धर्मार्थकाममोक्षं च विन्दति। इदा अथर्वमस्यां न देयं यो यदि मोहात् दास्यति स पापीयान् भवति। सहस्रावर्तनात् यं यं काममधीते तं तमेनेन साधयत्, अनेन गणपतिर्विषिञ्चति स वाग्मी भवति। चतुर्थाय मनंसो जपति स विद्यावान् भवति इत्यर्थवाक्यं। ब्रह्मदयाचरं विद्यान् विवेति कदाचनेति, यो दुर्वाङ्कुरैर्जति स वैश्रवणोपमो भवति, यो लज्जुयति स यशोवान् भवति, स मेधावान् भवति, यो मोदकसहस्रेण यति स वाञ्छितं फलं वाप्नोति, यः सजाय समिद्धर्भजति स सर्वं लभते, स सर्वं लभते। अष्टो ब्राह्मणान् सस्मं ग्राह्यत् सूर्यवशर्षि भवति,
सूर्यग्रहे महादद्वां प्रतिमा सन्नयति वा जत्ता सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेदा इत उपनिषत् ओं भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्ट्वागुंसस्तनूभिः वशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो हरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओं शान्ति शान्ति शान्तिः ओं सहना भवतु सहनौ भुनक्तु सह वीरं कर्वावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओं शान्ति शान्ति शान्तिः।